उजनन्यां महाकाल मोकारं ममलेश्वरं परलयां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावणे वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं भूसमेशं च शिवालये एतानि योर्तिङ्गानि सायं प्रातः पठे नरः सप्तजन्मकृतं पापम् अस्मृणः विनश्यति पापुहं पापकर्माहं पापात्म पापशम्भव त्राहि मां पार्वतीनाथ सर्वपापहरो भव कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्द्रे भवं भवानी सहितं नमामि। ॐ प्रार्थनां पूर्वक नमस्कारं समर्पयामि। ॐ सदाशिवाय नमः रुद्राय नमः महामृत्युञ्जय देवताभ्यो नमो नमः।